भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषारूढाय भीमाय व्याघ्रचर्मङ्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मधूलितदेहाय नागयोग्योपवीतिने रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलं युज्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमाथेशाय मङ्गलं मृत्युञ्जयाय शम्भाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय सन्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यजाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डाप्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्नः गणाष्टकं महादेवस्य देवस्य यः पठेन्न गणाष्टकम् अर्थसिद्धिमाप्नोति स सायुज्यं ततः परम् भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषारूढाय भीमाय व्याघ्रचर्मङ्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मधूलितदेहाय नागयोग्योपवीतिने रुद्राक्षमालभूषाय व्योमकेशाय मङ्गलं युज्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमाथेशाय मङ्गलं मृत्युञ्जयाय शम्भाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय सन्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यजाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डाप्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्नः गणाष्टकं महादेवस्य देवस्य यः पठेन्न गणाष्टकम् अर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्।